नमस्तेऽस्तु महामाये श्रीपीठेश्वरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमस्तु ते। नमस्ते गरुडारूढे कुलसुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमस्तु ते। सर्वगे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमस्तु ते। सिद्धिबुद्धिप्रदे देवी भक्ति मुक्तिप्रदायिनी मन्त्रमुक्ति सदा देवी महालक्ष्मी नमस्तु ते। आद्यन्ते रहिते देवी आद्यशक्ति माहेश्वरी जोगे न जोगे सम्भूता महालक्ष्मी नमस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमस्तु ते। पद्मासने स्थिते देवी परं ब्रह्मस्वरूपिणी परमेष्टि जगन्नाथ महालक्ष्मी नमस्तु ते। श्रोताम्बरे धरे देवी नाना अलङ्कारभूषिते जगत्स्थिते महामाया महालक्ष्मी नमस्तु ते। ॐ महालक्ष्मीष्टं जस्रोस्तं ज पठते भक्तिमान् सर्वसिद्धिमवाप्नोति राजं प्राप्नोति सर्वदा। एककालं पठनितं महापापविनाशक दुकालं ज पठनित्यं धनधान्यसमन्वितं त्रिकालं ज पठनित्यं महाशत्रुविनाशक महालक्ष्मी भवनितं प्रसन्ना वरदा शुभा। इतीन्द्रं कृत्यं श्री महालक्ष्मी सम्पूर्णम्। क्षमा प्रार्थना मन्त्रं मन्त्रतन्त्र क्रियाचार भावभक्तो नातिकृतं यदि चित्तं परिपूर्णं महालक्ष्मी तदस्तु मे। नमो विश्वरूपस्य भाष्य श्रीपद्मपद्मालये शुभे सर्वत्र प्रायमं देवी महालक्ष्मी नमस्तुते। वन्दे धनरात्रि महालक्ष्मी नमो नमामि। विष्णुशक्तचतुर्भुजा वैकुण्ठवासिनी श्रीहिं महालक्ष्मी नारायणी नमस्तुते।